श्री वाराहीद्वादशनामस्तोत्र शृणु द्वादशनामानि तस्या देव्या घटोद्भवः यदा कर्णनमात्रेण प्रसन्ना सा भविष्यति दण्डनाथा च सङ्केता समयेश्वरी తథా సమయ తమసేత వారాహీ పొత్రిణీ శివార్తీ చ మహాసేనా ఆజ్ఞక్రేశ్వరీ తథా అరిగ్ని చేతి సంప్రోక్తం నామ ద్వాదశకం మునే నామద్దావిఖ్యా वज्रपञ्जरमध्यगः सङ्कटे दुःखमाप्नोति न कदाचन मानवः एतैर्नामभिरभ्रस्ताः सङ्केतां बहुतुस्तुवुः तेषामनुग्रहार्थाय प्रचचाल च सा पुनः इति श्रीब्रह्माण्डपुराणे ललितोपख्याने सप्तदशोऽध्याये श्री, श्री द्वादशनामस्तोत्रं सम्पूर्णम्